श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलोहरिः चतुर्भुजात्तचक्रासी गदा शङ्खाद्युदायुधः देवकीनन्दनश्रीशो नन्दगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरशकटासुरभञ्जनः नन्दव्रजजनानन्दीसच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटोनघः नवनीतनवाहारो मुचिकुन्दप्रसादकः षोडशस्त्रिसहस्रे शः स्त्रिभङ्गी मधुराकृतिः शुकवागमृताद्बिन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरानन्तो धेनुकासुरभञ्जनः तृणीकृतृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परञ्ज्योतिर्यादवेन्द्रो यदूध्वहः वनमालीपि तवा पारिजातापहारकः गोवर्धनाञ्चलोद्धत्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मधुरानाथोद्वारकानायको बली बृन्दावनान्तसञ्चारी तुलसीदामभूषणः श्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुभ्या कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूरमल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च चा कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पा सत्यभामारतो जयी पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरः प्रतिष्ठात्ता बर्हि बर्हावतंसकः आर्धसारधिरव्यक्तो गीतामृतमहोदधिः कालीयफणि माणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणपरं ब्रह्मापन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम्